गुरुभ्यो नमः। हरिः ओम्। ॐ यशिनो नाम रूपाभ्यां या देवी सर्वमङ्गलाः तयोत्सं स्मरणात् पुंसां सर्वतो जयमङ्गलं लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषाम् इन्द्रियवरस्यामो हृदयोत्सोजनार्दन आपदामभर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। पूर्वसङ्कल्पप्राकारेणास्य श्रीयजमानः गोत्रस्य नामधेयस्य यक्किनलगोत्रोद्भवस्य रामबाबु नामधेयस्य तारामणि नामधेयस्य लोहित नामधेयस्य श्रावणी नामधेयस्य ऋषाङ्क नामधेयस्य जयान् नामधेयस्य जमिनील गोत्रोद्भवस्य वेङ्कन्न नामधेयस्य सुलोचना नामधेयस्य श्रीनिवास नामधेयस्य रमादेवी नामधेयस्य श्रीधर नामधेयस्य काव्य नामधेयस्य सुगुणम्మ नामधेयस्य कुटुम्बस्य बान्धवस्य श्री శ్రీ శ్రీ సహస్రలింగేశ్వర స్వామి అనుగ్రహ సిద్ధ్యర్థమితి పుష్పైః పూజయామి. ఆ పుష్పాలు ఇక్కడ వేయండి. ఓం శివాయ నమః, మహేశ్వరాయ నమః, శంభవే నమః, పినాకినే నమః, శ్రీ మహా భవానీ శంకర దేవతాభ్యో నమో నమః. నానావిధ పరిమళపత్ర పుష్పాని సమర్పయామి. ఓం హిరణ్యపాత్రం మదో పూర్ణం దదాతి మదవ్యోసానీతి ఏకదా బ్రాహ్మణముపహరతి ఏకదేవ యజమాన ఆయుస్తేజో దదాతి సామ్రాజ్యం భోజ్యం స్వరాజ్యం వైరాజ్యం పారమేష్ఠ్యం రాజ్యం మహారాజ్యమాధిపత్యం ఐకం సముద్రపర్యాయాస్యాత్ సార్వభౌమ సుమంగళ్యం సతతం దీర్ఘమాయు. అతః ఆనంద దివ్యమంగళకర్పూర నీరాజనం సమర్పయామి నమః. జయ నమః పార్వతీపతయే. హర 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 మహాదేవ శంభో శంకర పార్వతీ పరమేశ్వర అనుగ్రహ సిద్ధిరస్తు, సద్విద్యా ప్రాప్తిరస్తు, తథాస్తు.